कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरसार्दूल कर्तव्यं दैवमात्मिकम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरसार्दूल कर्तव्यं दैवमात्मिकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। मातः समस्तजगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनिश्रितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथदयिते दयानिधे। अत्र्यादिसप्तऋषयः समुपास्य सन्ध्या आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पञ्चाननाब्जभव षण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तु वन्दी भाषापतिः पठति वासरशुद्धिमारा शेषाद्रिशेखर विभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेल। नमो नारायणाय। இல்லை என்று சொன்ன பின்பும் இன்றியமையாது. தொல்லை தந்த போதும் எங்கள் தில்லை மாறாது. இல்லை என்று சொன்ன பின்பும் இன்றியமையாது. தொல்லை தந்த போதும் எங்கள் தில்லை மாறாது. வீர சைவர்கள் முன்னால் எங்கள் வீர வைணவம் தோற்காது. மன்னன் சொல்லுக்கு அஞ்சி என்றும் மேற்கு சூரியன் உதிக்காது. ராஜலட்சுமி நாயகன் சீனிவாசன் தான். சீனிவாசன் சே இந்த விஷ்ணுதாசன் நான். நாட்டில் உண்டு ஆயிரம் ராஜராஜன் தான். ராஜனுக்கு ராஜன் இந்த ரங்கராஜன் தான். நீருக்குள்ளே மூழ்கினாலும் நீதி சாகாது. நெஞ்சுக்குள்ளே வாழும் எங்கள் ஜோதி சாகாது. நீருக்குள்ளே மூழ்கினாலும் நீதி சாகாது. நெஞ்சுக்குள்ளே வாழும் எங்கள் ஜோதி சாகாது. வீசும் காற்று வந்து விளக்கணைக்கும் வெண்ணிலாவை அது அணைத்திடுமா? கொட்டும் வான்மழை நிலம் நனைக்கும் அந்த வானம் தன்னை அது நனைத்திடுமா? சைவம் என்று பார்த்தால் தெய்வம் தெரியாது. தெய்வம் என்று பார்த்தால் சமயம் கிடையாது. கல்லை மட்டும் கண்டால் உன்னுடைய நானும் தோல் பாவைதான். உந்தன் கைகள் ஆட்டி வைக்கும் நூல் பாவைதான். முகுந்தா முகுந்தா கிருஷ்ணா முகுந்தா முகுந்தா, வரம் தா வரம் தா பிருந்தாவனம் தாவனம் தா. जय जय राम जय जय राम जय जय राम जय जय राम सीता राम जय जय राम जय जय राम जय जय நீ இல்லாமல் என்றும் இங்கே இயங்காத பூமி, நீ அறியா சேதி இல்லை எங்கள் கிருஷ்ண சுவாமி. பின்தொடர்ந்து அசுரர் வந்தால் புன்னகைத்து பார்ப்பாய், கொஞ்ச நேரம் ஆடவிட்டு அவர் கணக்கை தீர்ப்பாய். உன் ஞானம் போற்றிடாத விஞ்ஞானமே இது, அறியாதார் கதை போலே அஞ்ஞானமே இது. அன்று அர்ஜுனனுக்கு நீ உரைத்தாயே பொன்னான கீதை, உன் மொழி கேட்க உருகுகிறாளே இங்கே ஓர் கோதை. வாராது போவாயோ வாசுதேவனே, வந்தாலே வாழும் இங்கு என் ஜீவனே. ஹே முகுந்தா முகுந்தா கிருஷ்ணா முகுந்தா முகுந்தா, வரந்தா வரந்தா பிருந்தாவனந்தா வனந்தா. மச்சமாக நீரில் தோன்றி மறைகள் தன்னை காத்தாய், கூர்மமாக மண்ணில் தோன்றி பூமி தன்னை மீட்டாய். வாமனன் போல் தோற்றம் கொண்டு வானளந்து நின்றாய், நரன் கலந்த சிம்மமாகி இரணியனை கொன்றாய். ராவணன் தன் தலையை கொய்ய ராமனாக வந்தாய், கண்ணனாக நீயே வந்து காதலும் தந்தாய். இங்கு உன்னவதாரம் ஒவ்வொன்றிலும் தான் உன் தாரம் நானே, உன் திருவடி பட்டால் திருமணமாகும் ஏந்திழ ஏங்குகிறேன். முதுகிடையும் அல்லும் பகலும் அனவரதமும் துதித்தால் கல்லும் சொல்லாதோ கவிஞர். பேரன்பிற்கும் பெரும் நட்புக்கும் உரிய அருமை நண்பர் சந்தோஷ் அவர்களே மற்றும் அவருடைய குடும்பத்தார்களே, அவருடைய பெருமுயற்சியாலே இன்றைக்கு இந்த பகுதியிலே ஒரு பேராலயம் எழுப்பி நிற்கிறது. அதனால இந்த வலைப்புறம் சார்ந்த இந்த பகுதி இருக்க, இது ரொம்ப வரலாற்றில் இடம்பெற்ற ஒரு பகுதி. தமிழ்நாட்டுல கூத்துக்கலை, அந்த கூத்துக்கலைக்கு விதை இந்த பகுதியில தான் விழுது. இந்த பகுதி வாழ் பெருமக்களே, உங்கள் அனைவருக்கும் முதலில் என்னுடைய பணிவான நமஸ்காரம். எனக்கு ரொம்ப ஒரு ஆச்சரியம், சந்தோஷ் அவர்களே பல வருடங்களாக தெரியும். அடிக்கடி வீட்டுக்கு வருவார். ஒரு பரம பெருமாள் பக்தர் அப்படிங்கிறதும் தெரியும். திருப்பதி போயிட்டு பிரசாதம்லாம் கொண்டு வருவார். கூடலழகர் கோயிலுக்கு தவறாமல் காலை வேளையிலே போய் அந்த விஸ்வரூப தரிசனம் செய்கிறவர். இப்படி அவரை பற்றி நிறைய சங்கதிகள். ஆனால் ஒரு ஜோதிடர் அவர், அதுவும் குறிப்பா ஆன்லைன்ல ரொம்ப புகழ்பெற்ற ஒரு ஜோதிடர். லோக்கல் ஜோதிடரா இருந்தாக்கா அந்த பகுதி மக்களுக்கு மட்டும்தான் அவர் பயன்படுவார். ஆன்லைன் அப்படின்னு சொல்லும் பொழுது பிரபஞ்சம் முழுக்க. அதனாலதான் என்னவோ அவருக்குள்ள அந்த பிரபஞ்ச சித்தி ஏற்பட்டு நான் வந்து பிரபஞ்சத்துக்கு உரியவன், சும்மா ஒரு மதுரையில் இருக்கக்கூடிய ஒரு டிவிஎஸ் நகருக்கோ அங்க இருக்கிற ஒரு சீனிவாசா தெருவுக்கோ மட்டுமல்ல, இந்த பகுதியில முதல்ல ஒரு இடத்தை வாங்கி அந்த இடத்துல இந்த 108 விருட்சங்கள், நட்சத்திர விருட்சங்கள் அப்படிங்கிற ஒரு விஷயத்தை இந்த இடத்துல ஸ்தாபிதம் பண்ணி அதற்கு பிறகு இந்த இடத்துல பெருமாளையும் எழுந்துள்ள பண்ணி இருக்கிற சிறப்பு. அது கடம்பவனமா இருந்தது. கடம்பவனம் எப்படி மதுரையா மாறிட்டு இது அமிர்தம் பட்ட பூமி. அமிர்தம் பட்ட பூமியின் அமிர்தத்துக்கு சாகாவரம். நம்ம மேல அமிர்தம் பட்டுடுச்சுன்னா நமக்கு சாவு கிடையாது, நித்தியம் அப்படின்னு அர்த்தம். அதனாலதான் ஒவ்வொரு இடத்துலயும் ஒரு விதமா சொல்லி இருக்கு. காசியில இறக்க முக்தி, திருவண்ணாமலையை நினைக்க முக்தி, திருவாரூரில் நம்ம அந்த தெருவுல நடக்க முக்தி அப்படின்னு சொல்லிட்டு ஒவ்வொரு ஸ்தலத்துக்கும் ஒரு சிறப்பு. அதுல மதுரையை சொல்லும் பொழுது மதுரையில் வசித்து இங்கேயே முடிந்து போவது பெரிய முக்தி. இங்க வாழறதுக்கே கொடுத்து வச்சிருக்கணும். அதை ஒருபடி மேல போய் சொல்லுவா, மதுரையை சுத்தின கழுதை கூட இந்த ஊரை விட்டு வெளியில போகாது. ஏன்னா அது முக்திக்கு வந்திருக்கு. அதுக்கு தெரியும் இந்த மண்ணை விட்டு போனா தனக்கு விமோச்சனம் இல்லை அப்படிங்கிறது அதுக்கு தெரியும். இப்படி இந்த மதுரை என்பதையை தொட்டு சிந்திப்பதற்கு நிறைய சங்கதிகள். कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरसार्दूल कर्तव्यं दैवमात्मिकम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरसार्दूल कर्तव्यं दैवमात्मिकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। मातः समस्त जगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनिश्रितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथदयिते दयानिधे। अत्र्यादिसप्तऋषयः समुपास्य सन्ध्या आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पञ्चाननाब्जभव षण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तु वन्दी भाषापतिः पठति वासरशुद्धिमारा शेषाद्रिशेखर विभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेलफूगद्रुमादिसुमनोहरपालिकानाम् आवादिमन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तमपञ्जरस्ताः पात्रावशिष्टकदलीफलपायसानि। भुक्त्वा सलीलमथ केळि सुखाः पठन्ति। शेषाद्रिशेखर विभो तव सुप्रभातम्। तन्त्री प्रकर्ष मधुरस्वनया विपञ्च्य गायत्यनन्तचरितं तव नारदोऽपि भाषा समग्रमसकृत्करसाररम्यम्। शेषाद्रिशेखर विभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धजङ्कारगीतनिनदैः सह सेवनाय निर्यात्युपान्तसरसी कमलोधरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषागणेन वरदग्निविमध्यमाने घोषालयेषु दधिमन्थनतीव्रघोषाः रोषात्कलिं विदधते ककुभश्च कुम्भाः। शेषाद्रिशेखर विभो तव सुप्रभातम्। पद्मेशमित्रशतपत्रकतालिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्या भेरे निनादमिव बिभ्रति तीव्रनादम्। शेषाद्रिशेखर विभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोऽर्थिनो हरविरिञ्च सनन्दनाद्याः द्वारे वसन्ति वरवेत्र हतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचलवेङ्कटाद्रिनारायणाद्रिवृषभाद्रिवृषाद्रिमुख्या आख्यां त्वदीयवसतेरनिशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवापरा शिवसुरेश कृशानुधर्मरक्षोऽम्बुनाथ पवमानधनादिनाथाः भद्राञ्जलिप्रविलसन्निजशीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। धाटेषु ते विहगराज मृगाधिराज नागाधिराज गजराज हयाधिराजाः स्वस्वाधिकारमहिमाधिकमर्दयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्पतिकाव्यसौरिस्वर्भानुकेतुदिविषत्परिषत्प्रधानाः त्वद्दासदासचरमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः कल्पागमाकलनया कुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमाश्रयन्तः मर्त्या मनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते। जलपते तव सुप्रभातम्। श्रीभूमिनायकदयादिगुणामृताब्धे देवादिदेव जगदेक शरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तम वासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणे श्रीवत्सचिह्न शरणागत पारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुहकुट्मललोलदृष्टे कल्याणनिर्मलगुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमठकोल नृसिंहवर्णिन् स्वामिन् परश्वत तपोधन रामचन्द्र शेषांश राम यदुनन्दन कल्किरूप श्रीवेङ्कटाचलपते तव सुप्रभातम्। येलालवङ्गघनसारसुगन्धितीर्थम् दिव्यं वियत्सरिति हेमघटेषु पूर्णम् धृत्वाद्यवैदिकशिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विकचानि सरोरुहाणि सम्पूरयन्ति निनदैः ककुभो विहङ्गाः श्रीवैष्णवा सततमर्थितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादयः सुरवरासमहर्षयस्ते सन्तः सनन्दनमुखास्तव योगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्य निजवैभव भक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्य निजवैभव भक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजा प्रज्ञां परातसुलभां परमां प्रसूते। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजा प्रज्ञां परार्थसुलभां परमां प्रसूते। कमलाकुचचूषुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। कमलाकुचचूषुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौळिमणे शरणागत वत्सल सारनिधे परिपालय मां वृषशैलपदे। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधशतैः त्वरितं त्वरितं वृषशैलपदे परया कृपया परिपाहि हरे। अधिवेङ्कटशैलमुदारमते जनताभिमतादिगदानरताः परदेव दयागतितानिरमै कमलादयितान्नवरं कलये। कलवेणुरवावशगोपवधू शतकोटिवृता स्मरकोटिसमाः प्रतिवल्लभिकाभिमता सुतदा वसुदेव सुतानवरं कलये। अभिरामगुणाकर दाशरथे जगदेकधनुर्धर धीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलधे। अवनीतनया कमनीयकरं रजनीचरचारुमुखाम्बुरुहम् रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघशरम् अपहाय रघुत्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं न नाथो न नाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयश्च प्रयश्च। विना वेङ्कटेशं न नाथो न नाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयश्च प्रयश्च। अहं दूरदृष्टे पदाम्बोजयुग्म प्रणामे च यागत्य सेवां करोमि। सकृत्सेवया नित्यसेवाबलं त्वं प्रयश्च प्रयश्च प्रभो वेङ्कटेश। अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोर्परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तक्षान्ति संवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोर्परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तक्षान्ति संवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन् कृपाजलनिधे श्रित सर्वलोकः सर्वज्ञशक्तनथ वत्सल सर्वशेषिन् स्वामिन् सुशील सुलभाश्रित पारिजात श्रीवेङ्कटेश शरणं शरणं प्रपद्ये। श्रीमन् कृपाजलनिदेशित सर्वलोकः सर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशील सुलभाश्रित पारिजात श्रीवेङ्कटेश शरणं शरणं प्रपद्ये। आनूपुरार्पित सुजात सुगन्धि पुष्प सौरभ्य सौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेश शरणं शरणं प्रपद्ये। सद्यो विकासि समुदित्वरसान्द्रनाद सौरभ्य निर्भर सरोरुह साम्यवार्ता सम्यक्षु साहसपदेषु विलेखयन्तौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। रेखामयध्वज सुधाकलशाकपत्र वज्राङ्कुशाम्बुरुह कल्पकशङ्खचक्रैः भव्यैरलङ्कृतकलौ परतत्त्वचिह्नैः श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। ताम्रोदराद्युतिपराजित पद्मरागौ बाह्ये महोभिरविभूतमहेन्द्रनीलौ उद्यन्यकांशुभिरुदस्तशशाङ्कभासौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकर पल्लवाभ्यां संवाहनेऽपि सपदि क्लममानगानौ कान्ता भवान्मनसगोचर सौकुमार्यौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। लक्ष्मीमहीतदनुरूपनिजानुभावनीलादिदिव्यमहिषीकर पल्लवानाम् आरुण्य सङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। नित्यानमद्विति शिवादिकिरीटकोटिः प्रत्युक्तदीप्तनवरत्नमहः प्ररोहैः नीराजनाविधिमुदारमुपाददानौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। विष्णो पदे परम इत्युदितः प्रशंसौ यौ मध्व उत्स इति भोग्यतयाभ्युपातौ भूयस्ततेति तव पाणितलः प्रदिष्टौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिह तौ करदर्शितौ ते श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। मन्मूर्तिकालियफणे विकटाटवेषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनाम् चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। अम्लानहृष्यधवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिल मनोनयनौ तवैतौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। प्रायः प्रपन्न जनता प्रथमावगाह्यौ मातुस्तनाभिव शिशोरमृतायमानौ प्राप्तौ परस्परधुलामतुलान्तरौ ते श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सतत सेव्यपदाम्बुजेन संसारतारकदयाग्रदृगञ्जलेन सौम्योपयन्तृमुनिनामवदर्शितौ ते श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सतत सेव्यपदाम्बुजेन संसारतारकदयाग्रदृगञ्जलेन सौम्योभयन्तृमुनिनामवदर्शितौ ते श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। श्रीशश्रिया घटिकया त्वदुपायभावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या। नित्याश्रिताय निरवद्य गुणाय तुभ्यं श्यां किङ्करो वृषगिरीश न जातु मह्यम्। श्रीशश्रिया घटिकया त्वदुपायभावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या। नित्याश्रिताय निरवद्य गुणाय तुभ्यं श्यां किङ्करो वृषगिरीश न जातु मह्यम्। श्रियकान्ताय कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रियकान्ताय कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोकसुभ्रुविभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाग्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम्। सर्वावयवसौन्दर्यसम्पदा सर्वचेतसा सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम्। नित्याय निरवद्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम्। आकालतत्त्वमश्रान्तमात्मनामनुपश्यता अतृप्यमृतरूपाय वेङ्कटेशाय मङ्गलम्। प्रायस्वशरणौ पुंसां शरण्यत्वेन पाणिना कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम्। दयामृततरङ्गिण्यास्तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम्। सृग्भूषाम्बरहेतीनां सुषमावहमूर्तये सर्वार्तिशमनायास्तु वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। मङ्गलाशासनपरैः मधाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरसार्दूल कर्तव्यं दैवमात्मिकम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरसार्दूल कर्तव्यं दैवमात्मिकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। मातः समस्त जगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनिश्रित जनप्रिय दानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथदयिते दयानिधे। अत्र्यादिसप्तऋषयः समुपास्य सन्ध्या आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पञ्चाननाब्जभव षण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तु वन्दी भाषापतिः पठति वासरशुद्धिमारा शेषाद्रिशेखर विभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेलफूगद्रुमादिसुमनोहरपालिकानाम् आवादिमन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तमपञ्जरस्ताः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमत केलिसुखाः पठन्ति शेषाद्रिशेखर विभो तव सुप्रभातम्। तन्त्री प्रकर्ष मधुरस्वनया विपञ्च्या गायत्यनन्तचरितं तव नारदोऽपि भाषा समक्रमसकृत्करसाररम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धजङ्कारगीतनिनदैः सह सेवनाय निर्यात्युपान्तसरसी कमलोधरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषागणेन वरदग्निविमध्यमाने घोषालयेषु दधिमन्तनतीव्रघोषाः रोषात्कलिं विदधते ककुपश्च कुम्भाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पद्मेशमित्रशतपत्रकतालिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्या भेरे निनादमिव बिभ्रति तीव्रनादम् शेषाद्रिशेखर विभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामिपुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोतिनो हरविरिञ्च सनन्दनाद्याः द्वारे वसन्ति वरवेत्र हतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचलवेङ्कटाद्रिनारायणाद्रिवृषभाद्रिवृषाद्रिमुख्या आख्यां त्वदीयवसतेरनिशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवापरा शिवसुरेश कृशानुधर्मरक्षोऽम्बुनाथ पवमानधनादिनाथाः त्वद्दाञ्जलिप्रविलसन्निजशीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। धाटेषु ते विहयराज मृगाधिराज नागाधिराज गजराज हयाधिराजाः स्वस्वाधिकारमहिमाधिकमर्दयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्पतिकाव्यसौरिस्वर्भानुकेतुदिविषत्परिषत्प्रधानाः त्वद्दासदासचरमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्ष निजान्तरङ्गाः कल्पागमाकलनयाकुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमाश्रयन्तः मत्या मनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायकदयादिगुणामृताब्धे देवादिदेव जगदेकशरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तमवासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणे श्रीवत्सचिह्न शरणागत पारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुहकुट्मललोलदृष्टे कल्याणनिर्मलगुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। नीलाकृते कमठकोल नृसिंहवर्णिन् स्वामिन् परश्वत तपोधन रामचन्द्र शेषांश राम यदुनन्दन कल्किरूप श्रीवेङ्कटाचलपते तव सुप्रभातम्। येलालवङ्गघनसारसुगन्धितीर्थम् दिव्यं वियत्सरिति हेमघटेषु पूर्णम् धृत्वार्यवैदिकशिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विकचानि सरोरुहाणि सम्पूरयन्ति निनदैः ककुभो विहङ्गाः श्रीवैष्णवा सततमर्थितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादयः सुरवरासमहर्षयस्ते सन्तः सनन्दनमुखास्तव योगिवर्याः दामान्तिके तव हि मङ्गलवस्तुहस्ताः। श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैकसिन्धो संसारसागर समुत्तरणैकसेतो वेदान्तवेद्य निज वैभव भक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैकसिन्धो संसारसागर समुत्तरणैकसेतो वेदान्तवेद्य निज वैभव भक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजा प्रज्ञां परार्थसुलभां परमां प्रसूते। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजा प्रज्ञां परार्थसुलभां परमां प्रसूते। कमलाकुचचूषुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। कमलाकुचचूषुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमणे शरणागतवत्सलसारनिधे परिपालय मां वृषशैलपते। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधशतैः त्वरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे। अधिवेङ्कटशैलमुदारमते जनता विमतादिगदानरता परमेव दयागतितानि रमै कमलादयितानवरं कलये। कलवेणुरवावशगोपवधू शतकोटिवृता स्मरकोटिसमाद् प्रतिवल्लभिकाभिमता सुखदा वसुदेव सुतानवरं कलये। अभिरामगुणाकर दाशरथे जगदेकधनुर्धर धीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलधे। अवनीतनया कमनीयकरं रजनीचरचारुमुखाम्बुरुहम् रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघशरम् अपहाय रघुत्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं न नाथो न नाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयश्च प्रयश्च। विना वेङ्कटेशं ननाथो ननाथ सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयश्च प्रयश्च। अहं दूरदृष्टे पदाम्बोजयुग्म प्रणामे च सेवां करोमि। सकृत्सेवया नित्यसेवाबलं त्वं प्रयश्च प्रयश्च प्रभो वेङ्कटेश। अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोर्परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तक्षान्ति संवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोर्परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तक्षान्ति संवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन् कृपाजलनिधे श्रित सर्वलोकः सर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशील सुलभाश्रित पारिजात श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। श्रीमन् कृपाजलनिधे श्रित सर्वलोकः सर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशील सुलभाश्रित पारिजात श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। आनुपुरापित सुजात सुगन्धि पुष्प सौरभ्य सौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। सद्यो विकासि समुदित्वरसान्द्रनाग सौरभ्य निर्भर सरोरुह साम्यवार्ताम् सम्यक्षु साहसपदेषु विलेखयन्तौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। रेखामयध्वज सुधाकलशातपत्र वज्राङ्कुशाम्बुरुह कल्पकशङ्खचक्रैः भव्यैरलङ्कृतकलौ परतत्त्वचिह्नैः श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। ताम्रोदराद्युतिपराजित पद्मरागौ बाह्ये महोभिरविभूतमहेन्द्रनीलौ उद्यन्यकांशुभिरुदस्तशशाङ्कभासौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकर पल्लवाभ्यां संवाहनेऽपि सपदि क्लममादधानौ कान्ता भवान्मनसगोचर सौकुमार्यौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। लक्ष्मीमहीतदनुरूपनिजानुभावनीलादिदिव्यमहिषीकर पल्लवानाम् आरुण्य संक्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। नित्यानमद्विति शिवादिकिरीटकोटिः प्रत्युक्तदीप्तनवरत्नमहः प्ररोहैः। नीराजनाविधिमुदारमुपाददानौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। विष्णो पदे परम इत्युदितः प्रशंसौ यौ मध्व उत्स इति भोग्यतयाभ्युपातौ। भूयस्ततेति तव पाणितलः प्रदिष्टौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति। भूयोऽपि मह्यमिह तौ करदर्शितौ ते श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। मन्मूर्तिकालियफणे विकटाटवेषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनाम् चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। अम्लानहृष्यधवनीतरकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिल मनोनयनौ तवैतौ श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। प्रायः प्रपन्न जनता प्रथमावगाह्यौ मातुस्तनाभिव शिशोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सतत सेव्यपदाम्बुजेन संसारतारकदयाद्रदृगञ्चलेन सौम्योपयन्तृमुनिनाममदर्शितौ ते श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सतत सेव्यपदाम्बुजेन संसारतारकदयाद्रदृगञ्चलेन सौम्योभयन्तृमुनिनाममदर्शितौ ते श्रीवेङ्कटेश शरणौ शरणं प्रपद्ये। श्रीशश्रिया घटितया त्वदुपाय भावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवद्य गुणाय तुभ्यं श्यां किङ्करो वृषगिरीश न जातु मह्यम्। श्रीशश्रिया घटिकया त्वदुपाय भावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवद्य गुणाय तुभ्यं श्यां किङ्करो वृषगिरीश न जातु मह्यम्। श्रियकान्ताय कल्याणनिधये निधयेर्तिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रियकान्ताय कल्याणनिधये निधयेर्तिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोकसुभ्रुविभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाग्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम्। सर्वावयव सौन्दर्य सम्पदा सर्वचेतसा सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम्। नित्याय निरवद्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने। प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम्। आकालतत्त्वमश्रान्तमात्मनामनुपश्यता अतृप्यमृतरूपाय वेङ्कटेशाय मङ्गलम्। प्रायस्वशरणौ पुंसां शरण्यत्वेन पाणिना कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम्। दयामृततरङ्गिण्यास्तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम्। सृग्भूषाम्बरहेतीनां सुषमावहमूर्तये सर्वार्तिशमनायास्तु वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। मङ्गलाशासनपरैः मधाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। मङ्गलाशासनपरैः मधाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्।